कारितिपदिं हवामहे वसो मम अहमजानि गर्भधम त्वमजासि गर्भधम त्रिष्टुजगत्या निष्टुपङ्क्त्या सह बृहत् स्नेहा काकुप्सोचेभिः संयन्तत्वा द्विपदा जाः सदुपदा स्त्रिपदा जाः सखट्पदाः विच्छन्दा जाः सच्छन्दाः सहस्तो माः सह छन्दस आवृतः सह ब्रमारिखयः सप्तदेव्याः पूर्वेखाम् पन्थामनुदृश्य धीरा अन्वालेभिरेरथियो नरश्मिन्न ॐ जज्जाग्रतो दूरमुदैति दैवन्तः तदु सप्तस्य तथैवैति दूरङ्गमम् ज्योतिखाम् ज्योतिरेकम् तन्मे मनः शिवसङ्कल्पमस्तु न्यपसो मनीखिणो स्ने गृह्णवन्ति पिदथे कुधीराः जदपूर्वम् जक्षमन्तः प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु जक्षमन्तः प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु चतुर्ज्ञानमुत चेतो ध्रतिसज्ज्योतिरन्तरमृतम् प्रजासो स्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु भुवनम् भव्यत्वारिग्रहीतममृतेन सर्वम् माजेनज्ञस्तायते सप्ताहोता तन्मे मनः शिवसङ्कल्पमस्तु सामजजो गुङ्खिजस्मिन् प्रतिष्ठिता रतनाभाविवाराः जस्म्योषितगुं सर्वमूतम् प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु सुखारतिरसवानि वजन्मनुख्यान्ने नीयते भेषुविर्वाजिन इव जतचिरञ्जविष्ठन् तन्मे मनः शिवसङ्कल्पमस्तु हरिः ओम्।